श्रीगुरुभ्यो नमः हरिः ॐ आगमार्थं तु देवानाङ्गमनार्थं तु रक्षतां कुरुघण्टारवन्देवताह्वानलाञ्छनम् एष रक्षो हर श्रीमान् सर्वासविनाशनः अनेन घण्टामभ्यर्थवादजेत्तां मनोहरं देहो देवालयः प्रोक्तो जीवो देवस्य नाशवः त्यजेतज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत् अथ द्वारपालकपूजां करिष्ये ॐ पूर्वद्वारे द्वारश्रीर्महाधात्रे नमः नमः दक्षिणद्वारे द्वारश्रीर्मः चन्दार्मः प्रचण्डार्मः पश्चिमद्वारे द्वारश्रीर्मः जजाय नमः विजयाय नमः उत्तरद्वारे द्वारश्रीर्मः शङ्खनिधये नमः पुष्पनिधये नमः द्वारपालकपूजां समर्पयामि ओं ह्रीं परमात्मा दिशेष गुरुपारम्यक्रमेण स्वरूपादां पुजं यावत्ता प्रणौमि आसनं द्रस्य पृथिव्याः मेरुपृष्ठ ऋषिः सुतलं छन्दः कूर्मो देवता आधारशक्तिकमलासनाय नमः पृथ्वीत्वया धृता लोकादेवित्वं विष्णुना धृता तुञ्जधारजवान् देवी पवित्रं गुरुशासनं कूर्मासनाय नमः अपसर्पन्तु ते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारस्तेन शन्दुषवाद्यना तीक्ष्णदमष्ट्रमहाकाया कल्पान्तदहनोपमा भैरवाय नमस्तुभ्यमनुज्ञान् धातुमर्हसि अपक्रामन्तु भूताद्या सर्वे ते भूमिभारकाः सर्वेषां विरोधेन ब्रह्मकर्म समारभे ॐ क्षं रं लं यम् अस्त्राय फट् ॐ गुङ्गुर्भ्यो नमः गङ्गणप्रजैर्मातुं दुर्गा जीवाक्षं क्षेत्रपालान्वसं सरस्वतीर्मापं परमात्मने नमः प्रणवस्य परब्रह्म ऋषिः देवी गायत्री छन्दः परब्रह्म परमात्मा देवतां प्राणायामि विनियोगः ॐ भूः ॐ भुवः ॐ सुवः ॐ महः उञ्जनः ॐ तपः ॐ सत्यम् ओम आपो ज्योतिरसोपदं ब्रह्मभूर्भुवस्वरोम ओं नमो नारायणाय गंगाद्या सर्वतीर्थाः सन्निहिताः सन्तु श्री गंगे श्री भागीरथी तच्छंयोताप्रणीमहे गातुं यज्ञाजा गातुं यज्ञप्रजरैवे स्वस्तिरस्पुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्निगातुभे शतमिन्नो सुर्वरे शञ्चतुष्पदे ओं शान्तिः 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 आत्मशरीरस्तु कलशार्चनं करिष्ये कलशस्य मुखे विष्णुः कण्ठे रुद्रसमाहिताः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणास्पदाः क्षुषाग्रा सर्वे सप्तद्वीपावसुन्दराः ऋग्वेदोऽथ यजुर्वेदः सामवेदो ह्यधर्मणः अङ्गैष्टसेना सर्वे कलहंसमाहिताः तन्गायत्री सावित्री शान्तिपुष्टिकरी तथा आयान्तु मम देहस्य दुर्दक्षिणकारकाः सर्वे समुद्राश्रितस्तीर्थानि जलदार्दाः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धुकावेरी जलेऽस्मिन् सन्निधिं कुरु कलशदेवताभ्यो नमः ध्यान आवाहनादि षोडशोपचारपूजा समर्पयामि आत्मने नमः अंतरात्मने नमः परमात्मने नमः गन्धपुष्पाक्षत धूपदीप नैवेद्य नमस्कारादोपचार पूजा समर्पयामि स्वदक्षिणदिग्भागे भूमौ चतुरस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य प्रक्षालितमाधारं शङ्खं निधाय ॐ ॐ ॐ इति प्रणवेन जलमापूर्य शङ्खाय नमः चक्राय नमः क्षं नरषी भव ठम् अमृती भव शङ्खं चन्द्रार्कदैवत्यं मध्ये ब्रह्मदैवता पृष्ठे प्रजापतिस्तत्र अग्रे गङ्गा सरस्वती पाञ्चजन्यायुग्मे पद्मगर्भाय धीमहि तन्न शङ्खः प्रचोदयात् पाञ्चजन्यायुग्मे पद्मगर्भाय धीमहि तन्न शङ्खः प्रचोदयात् पाञ्चजन्यायुग्मे पद्मगर्भाय धीमहि तन्न शङ्खः प्रचोदयात् शङ्खतीर्थं कलशोदके निक्षिप्य देवस्य मूर्ध्निस्त्रिः प्रोक्ष्य पूजोपकरणं प्रोक्ष्य आत्मानं प्रोक्ष्य शङ्खमध्यसितं त्वजं भ्रावितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यायुतं दहेत् भूदीपदेवीरूपस्त्वं कर्मसाक्षी हि विघ्नगत यावत् कर्मसमाप्तिः स्यात् तावत् त्वं शुश्रो भव दीपाधारयन्त्रा नमः महालक्ष्मीर्मा षोडशोपचारपूजा समर्पयामि करिष्यमाणकर्मणः निर्विघ्नेन परिसमाप्त्यर्थं श्रीमहागणपतिप्रसादसिद्ध्यर्थं महागणपतिपूजां करिष्ये ॐ गणानां त्वा गणपतिगुं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् ॐ भूर्भुवस्वरों श्रीमन्महागणाधीश्वरम् आवाहयामि आवाहितमहागणपतये नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादारुणजोः पाद्यं पाद्यमस्तजोः अर्घ्यमर्घ्यं समर्पयामि मुखे आचमनीयमाचमनीं समर्पयामि स्नानं समर्पयामि अस्तं समर्पयामि उपवीतं समर्पयामि आवरणं समर्पयामि गन्धपुष्पाक्षतां समर्पयामि नाम पूजां करिष्ये सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः बालचन्द्राय नमः गजाननाय नमः महागणपतये नमः द्वादशनाम पूजां समर्पयामि वनस्पतिरसोत्पन्नगन्धाढ्यो धूपोत्तमहाग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि साज्यं त्रिवर्तसंयुक्तं मन्दिराय योजितं मया दीपं ग्रहाणदेवेशा त्रैलोक्यविलापः दीपं दर्शयामि नैवेद्यार्थे विश्वामित्र ऋषिः गायत्री छन्दस्सविता देवता तत्सवितुर्वरेण्यं भर्गो देवश्रीमहि धियो यो नः प्रचोदयात् ठम् अमृती भव ऋतं त्वा स्तेन परिषिञ्चामि
महागणपतये नमः। नैवेद्यार्थे इदं कदलीफलं नमः। नैवेद्यं निवेदयामि तत्सदमृतमस्तु अमृतोपस्महे स्वाहा। ओम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा दानाय स्वाहा सुभानाय स्वाहा। ओम ब्रह्मणे स्वाहा। कृपया प्रगृह्यतामध्यमृतपानीयं समर्पयामि। समर्पित कदलीफलं नमः। नैवेद्यं विसर्जयामि। तृप्तिरस्तु। नीराजने विनियोगः। नीराजनार्थे पुष्पाक्षतां समर्पयामि। सकलाराधनैश्वर्चितमस्तु। क्षेत्रस्याधिपतिं प्रार्थयेत्। ओम क्षेत्रस्य पतिना जगं हिते देवनामसि रामश्वं पोषजित्नासरो गृणातीर्षे क्षेत्रपालाय नमः। वास्तो अश्वते प्रजानीष्यस्मान् स्वावेशो अनमीवो भवानः। यत्त्वेमहे प्रतिदन्नो जुषस्व छन्न एधिद्विपदे शञ्जुष्पदे अमीवः वास्तो अश्वते विश्वारूपाण्याविशन् सखा आसुषेव एदिनः। गणपतिक्षेत्रपालवास्तोष्पदिभ्यां नमः। प्रार्थयामि नमस्करोमि। हिरण्यगर्भः समवर्तनाग्रे भूतस्य जातः आसीत् सदाधार पृथिवीं जामुते मां कस्मै देवादभिषा विधेम। सुवर्णपुष्पदक्षिणां समर्पयामि। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विघ्ननादो गणाधिपः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः। द्वादशीतानि नामानि यः पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनो ध्यायेत् सर्वविघ्नोपशान्तये। ओम स्वस्ति श्री कृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहनवर्षे बौद्धावतारे अस्मिन् वर्तमाने व्यावहारिके प्रभवादिषष्टि संवत्सराणां मध्ये क्रोधिना ब्रह्मत्सरस्य दक्षिणायने वर्षऋतौ श्रावणमासे शुक्लपक्षे अद्य एकादश्यायां तिथौ वासरस्तु बृहस्पतिवासरयुक्तायां शुभवार शुभयोग शुभकरण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषण विशिष्टायां शुभतिथौ प्रदीप नामधेयस्य हस्तानक्षत्रे कन्याराशौ श्रीकण्ठेश्वर नामधेयस्य ज्येष्ठानक्षत्रे वृश्चिकराशौ जातस्य चन्द्रशेखर नामधेयस्य कर्काटकराशौ जातस्य पुष्यानक्षत्रे श्वेतानाम्न्याः उत्तराषाढानक्षत्रे जातायाः राणीनाम्न्याः कुम्भराशौ जातायाः रम्या सतीश नामधेयस्य मिथुनराशौ जातस्य श्रीनिवासशर्मणः अश्विनीनक्षत्रे मेषराशौ जातस्य प्रकाश नामधेयस्य उत्तरानक्षत्रे सिंहराशौ जातस्य बसवराजनामधेयस्य मूलानक्षत्रे धनुराशौ जातस्य गुरुप्रसादनामधेयस्य शतभिषानक्षत्रे कुम्भराशौ जातस्य सर्वेषां सहकुटुम्बानां क्षेमस्थैर्यवीर्य अभजाजुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षाख्य चतुर्विधफलपुरुषार्थसिद्ध्यर्थं समस्तविधसौभाग्यप्राप्त्यर्थम् इह जन्मनि जन्मजन्मान्तरे वा बाल्यकौमारयौवनवार्धकेषु जाग्रत्स्वप्नसुप्त्यवस्थासु मनोवाक्काय कर्मेन्द्रिय ज्ञानेन्द्रिय व्यापारैः कामक्रोधलोभमोहमदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु ब्रह्महत्यासुरापानश्चरणस्तेय गुरुतल्पगमन उद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रव्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रह वृक्षच्छेद धान्यरोप्य पुरस्तेज शूद्रप्रेष्यत्व अंतहीन सख्य सुतत्याग दार विक्रज मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्व निष्कृत भाषण क्षेत्र हरणादि आतताजित्वदोष परिहारार्थं दत्तापहरण प्रेष्यत्व विघातन परवंचन परनंदन परधन प्रदारापहरण मांसादि निषिद्ध भक्षण निमित्तानां जारहस्थ पंचमहायज्ञादि आकरण निमित्तानां महापातकानां अतिपातकानां उपपातकानां अपपातकानां संकलीकरणानां मलिनीकरणानां अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जाग्रतः सकृत्कृतानाम् अज्ञानतश्चाभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थं महादेवादीनां प्रसादसिद्ध्यर्थम् आदित्यात्मक श्रीरुद्रप्रसादसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाण समस्तरोगपीठपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसादसिद्ध्यर्थं प्रसादेन करिष्यमाण कर्मणः अतिशयफलसिद्ध्यर्थं परेः कृत क्रियमाण करिष्यमाण
सकल मंत्र तंत्र यंत्र औषध विषचूर्ण प्रयोग कृत्या जनित सकल उपद्रव शांत्यर्थम आध्यात्मिक आदिदैविक आधिभौतिक नवनव जनित तापत्रय निवृत्त्यर्थम गृहे वसतां त्रिपदां चतुष्पदां च नीरोग्य शतायुष्यसिद्ध्यर्थम पुत्र पौत्र धन धान्य तेजो लक्ष्म्यादि सकल संपत् समृद्ध्यर्थम श्री बसवेश्वर क्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थम क्षेत्रे संकल्पित जीर्णोद्धार कार्य निर्विघ्नेन परिसमाप्त्यर्थम श्री बसवेश्वरस्य पूर्णानुग्रह पूर्ण प्रसाद सिद्धि द्वारा सिद्ध्यर्थम श्री परमेश्वर प्रीत्यर्थम अतिरुद्र महायाग महाप्रायश्चित्त मंगल शिवाराधनम अक्षरकोटि जपयज्ञाराधनं कर्म करिष्ये निर्विघ्नेन परिसमाप्त्यर्थम वेदोक्त गणपति प्रार्थनं करिष्ये ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुष्टुवागुं स्वस्तनूभिः व्यशेम देवहितं जरायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराजीकरन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः महागणपतये नमः प्रार्थनां समर्पयामि। ओम नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्तिञ्जनाय ऋषिमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशादोपीतने पुष्टानां पतये नमो नमो भवस्य हेति जगतां पतये नमो नमो रुद्राय तथाभिने क्षेत्राणां पतये नमो नमः सूतायाहं जाजवनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दजते पुत्रीणां पतये नमो नमः कृष्णवीताय धापते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुरिमते तस्कनानां पतये नमो नमो वञ्चते परिवञ्चते स्ताजूतां पतये नमो नमो निषेरवे परिचराजारण्यानां पतये नमो नमः श्रिकाभिभ्यो जिघागुं सद्भ्यो मुष्मदां पतये नमो नमो शिवद्भ्यो नक्तञ्जरद्भ्यः प्रगन्तानां पतये नमो नमः उष्णीषणे गिरिचराजकुलुञ्चानां पतये नमो नमः इषुवद्भ्यो तन्नाभिभ्यश्च वो नमो नमः आतन्दानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च दानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमः आव्याधिनेभ्यो विद्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रगुंहतेभ्यश्च वो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्चेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो तथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषकृद्भ्यो धन्वकृद्भ्यश्च वो नमो मृगजुभ्यश्वनिभ्यश्च वो नमो नमश्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः प्रवर्तिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिबिविष्टाय च नमो मीढुष्टमाय च सुपदे च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्रिजाय च प्रथमाय च नमः आशवेचाजिराय च नमः शीघ्रजाय च हेभ्याय च नमः ऊर्व्याय च वस्तुन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगद्भाय च नमो जघन्याय च बुद्धिजाय च नमः सोऽभ्याय च प्रतिहर्याय च नमो याम्याय च क्षेम्याय च नमः
उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चासुरथाय च नमः शूराय चावभिन्दते च नमो ब्रह्मिणे च वरूथिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे तेषु धिमते च नमस्ते कृष्णेशवेतायुधने च नमः स्वायुधाय च सुषन्दने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वृष्याय च नमो मेघ्याय च विद्युत्याय च नमः एभ्यजाय च तप्याय च नमो वाक्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अर्णाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे पथाय च दूरे पथाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे तमजो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतदाय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च पार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः शुष्प्याय च फेन्याय च नमः सिगत्याय च प्रवाह्याय च नम इरण्याय च प्रपथ्याय च नमः किंशुलाय च क्षरणाय च नमः कवर्दिने च पुलस्तजे च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदय्याय च वेष्ठ्याय च नमः पागं सुव्याय च रदस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सोर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमोपगुरमाणाय चाभिघ्नते च नमः आखिलते च प्रखिलते च नमो वह्किलिकेभ्यो देवानागं हृदयेभ्यो नमो निक्षीणकेभ्यो नमो जिन्नुत्केभ्यो नमः आनिर्हतेभ्यः ॐ सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानो भगवः पराचीनामुखाकृति ॐ साम्बसदाशिवरुद्रान् भूर्भुवस्वरोम् आवाहयामि आवाहित साम्बसदाशिवरुद्राज नमः ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं करिष्ये ॐ नमो भगवते रुद्राय हरिः ॐ नमस्ते रुद्रमन्यव उतो दैशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामते नमः यात ईशु शिवतमा शिवं बभूवते धनुः शिवाशरव्या जातवतजानो रुद्रमणया याते रुद्रशिवा तनूरघोरा पापगाशिनी सजानस्तनुवाशन्तमजा गिरिशन्ताभिचाकशीः यामिषुं गिरिशन्तहस्ते भवर्षस्तवे शिवाङ्गिरित्रतां कुरुमाहि पुंसेः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छापदामसि यथा नः सर्वमिज्जगदयक्ष्मगं सुमनाशत् अध्यवोचदसि वक्ता प्रथमो दैव्योऽभिषग् हेगश्च सर्वा अञ्जम्भयन् सर्वा अश्चयातथान्यः असौ यस्ताम्रो अरुण उत बभ्रुस्मङ्गलः ये चेमागुं रुद्राभितो दिक्षुश्रिताः सहस्रशो वैशाखं हेणजीमहे असौ यो वसर्पति नीलग्रीवो विलोहितः तथैनं गोपादृशं दर्शं दहार्यः तथैनं विश्वाभूताद्दृष्टो वृणयातिरः नमो अस्तु नीलग्रीवाय सहस्राक्षाय विदुषे भोजे असुरत्सारोहन्तेभ्यो कर्णवः प्रमुञ्च धन्वनस्तभुजोरार्तियोर्जाम् याश्च त्रयहस्तविषवःपराता भगवोप अवतत्यथनुष्पगं सहस्राक्षरते शुभे वीर्यशल्याधां मुखाशिको नस्वनाभव सिद्ध्यं धनुः प्रवर्धिनो विशल्यो बाणपाकुमुक्ता अनेषं नस्येष महापुरस्य निषङ्गतिः याते हेतन्नेषु स्तमहस्ते भूवते धनुः यास्नानविश्वतस्त्वहयक्ष्मता परिभुजा नमस्ते अस्तादिभाजाना तुदादिभस्वे वाभ्यां हृदे नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतरस्तान् वृणक्वविश्वतः अथो य ईश्वरिस्तमारे अस्मिन्निषेषितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशां च पतते नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतते नमो नमः सस्पिञ्जराय ऋषीपते पथीनां पतते नमो नमो
बभ्रुषाय विव्याधिनेन्दां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्ति जगतां पतये नमो नमो रुद्राजाताविदे क्षेत्राणां पतये नमो नमः सूताय हञ्जाय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे पाणिजाय कक्षाणां पतये नमो नमो भुवन्तये भारेवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दजते पत्नीनां पतये नमो नमः कृष्णवीताय धापते सत्त्वनां पतये नमः नमः सहमानाय व्याधिन व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते पुष्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्ताजूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रिकादिभ्यो जिघागुं सद्भ्यो मुष्टदां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यः प्रगन्तानां पतये नमो नमः उष्णीषिणे गिरिचराजकुलञ्चानां पतये नमो नमः इषुमद्भ्यो तन्माविभ्यश्च वो नमो नमः आतन्दानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च दानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्यप्तकेताय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च क्षिपिपिष्टाय च नमो मीठिष्टमाय च शुभते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवृद्धने च नमो अग्रियाय च प्रथमाय च नमः आशवे चाचिराय च नमः शीघ्रयाय च श्रीभ्याय च नमः ऊर्व्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परदाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्धिजाय च नमः स्वोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च सुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो तन्दुभ्याय च हरण्याय च नमो दृष्टवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च श्रुतिमते च नमस्ते कृष्णे शवे च युधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वृष्याय च वृष्याय च नमो मेघ्याय च विद्युत्याय च नमः एध्रजाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय च नमः शम्भवे च मजोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च पार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च आद्याय च नमः शिष्याय च फेन्याय च नमः श्रीकत्याय च प्रवाह्याय च नम ईरण्याय च प्रपथ्याय च नमः हिंशिलाय च क्षरणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ठ्याय च नमः पाकं सव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सौर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमोपगुरमाणाय च विघ्नते च नमः आखिदते च प्रक्षिदते च नमो वह्किरिकेभ्यो देवानागम्भुवजेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्नत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवतुकेभ्यः द्रापे अन्धसस्पते तरिध्वन्नीललोहिता येषां पुरुषाणाम् येषां पशूनाम् आभेर्मा रोमो येषां किञ्चनाभवत् या ते रुद्रशिवा ततो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तजानो मृडजीवसे इमागुं रुद्राय तपसे कपर्दिने क्षजद्वीराय प्रभरामहे मतिम्
यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो वयस्कधिक्षदद्वीराय नमसा विधेमते यच्छन्दजोष्टमरुराजते पिता तदस्यामदवरुद्रप्रणीतौ मानो महान्तपुतमानो अर्भकं मान उक्षन्तपुतमान उक्षितं मानोपधेः पितरं मोतमातरं प्रजामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनजे मान आयुषि मानो गोषमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभावितोपधेर्हविष्पन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षरद्वीराय सुन्दवस्मेते अस्तु रक्षा च नो अधिजदेव ब्रोह्यथा च नः शर्म यच्छद्विरहाः स्तुहि श्रुतं गर्तहुदञ्जुमानं मृगन्नभिमुपहत्वमुग्रं मृडाचरित्रे रुद्रस्तमानो अन्यन्ते अस्मन्निव बन्धु सेनाः परिणो रुद्रस्य हेतर्व्रणक्तुमरित्वेषस्य दुर्मतिरखायोः अवस्थिता मघवध्वस्तनुष्वमीध्वस्तोकाय तनजाज वृडजा मीढुष्टमशिवतमशिवो न सुमना भव परमे वृक्ष आयुसन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रताकहि विकिरिदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगं हेतजोऽन्यवस्मन्निव पन्दुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानो भगवः पराचीना मुखाकृति सहस्राणि सहस्रशोषे रुद्राधिभूम्यां तेषागुं सहस्रजोजने वसन्वाचिर्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवा अधि नीलग्रीवाश्रिकण्ठा अशर्वा अधाख्यमातराः नीलग्रीवाश्रिकण्ठादिवगं रुद्रा उपश्रिताः ये वृक्षेषु सुत्पञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतजो विशिखासः कपर्दिनः ये अन्नेषु विविध्यन्ति पात्रेषु भृतोजनान् ये पथां पतिरक्षर ऐलप्रदायव्युतः ये तीर्थानि प्रचरन्ति शुकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च रुद्रावितस्थिते तेषागुं सहस्रजोजने वसन्वारिन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिविजेषामन्नं वातो वर्षविषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्द्वास्तेभ्यो नमस्ते नो प्रलयन्तु तेजं विष्णो यश्च नो द्वेष्टितं भोजम्भेर्धामि हर नमः पार्वतीपतये हर हर महादेव त्र्यम्बकं यदामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ये ते सहस्रमयुतं पाशा मृत्योर्मर्त्याय हन्तवे तान् यज्ञस्य मायजा सर्वानवयजामहे मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युन्मे पाहि सदाशिवो महाभिषेकस्नानं समर्पयामि इवं वस्त्राणि पीवसामसा तेजवोरच्छिद्रामन्तवो सर्गाः अवातिरतमृतान् विश्वा आरुतेर्मित्रावरुणाश्चेथे वस्त्रयुग्मं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत्सारं पुरस्तात् आयुष्यमग्रं मृदं शुभ्रं यज्ञोपवीतं परमस्तु तेरः यज्ञोपवीतार्थे पुष्पाक्षतां समर्पयामि गन्धद्वारान्दुराधृषान् नित्यपुष्टाङ्गरीषणीम् ईश्वरीं सर्वभूतानां तामिहोपदेश्यं गन्धान् धारयामि अर्चित प्रार्चित प्रजमेधासो अर्चितार्चन्दपुत्रका उदपुरन्न धृष्टर्चिता अक्षतान् समर्पयामि आजने देवराजने दूर्वारोहन्तु पुष्पणीः हृदाश्च पुण्डरीकाणि भद्रस्य ग्रहा इवे पुष्पाणि च समर्पयामि ओं वामाजीर्मा ज्येष्ठाजीर्मा रौद्रीर्मा कालीर्मा कलविकलन्नीर्मः बलविकलन्नीर्मः बलप्रमथन्नीर्मः मनोन्मन्नीर्मः नवशक्तिपूजां समर्पयामि ओं नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगपद्मपीठात्मने नमः सुवर्णपीठं कल्पयामि स्वात्मसमस्तवजं शुद्धं त्वामद्य परमेश्वर अरण्यामिव हव्याशं मूर्त्यामावाहयाम्यहम् ओं भूद्भुवस्वरों सशक्तिसाङ्गसायुधसभाहसपरिवार सर्वालङ्कारभूषितश्री साम्ब सदाशिवमूर्तरेर्वं भूर्भुवस्वरोम् आवाहयामि आवाहितो भव संस्थापितो भव सन्निहितो भव निरुद्धो भव अपकुण्ठितो भव प्रतीकरणो भव व्याप्तो भव प्रसन्नव्रतो भव क्षमस्वासान्निध्यङ्गो ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् इदमर्घ्यमिदमर्घ्यं वामदेवऋषि पङ्कश्चन्दः सदाशिवरुद्रो देवता बिभ्रद्दोर्भिः कुठारं मृगभजवरो सुप्रसन्नो महेशः नानालङ्कारदीप्तं सरसिदनिलजो व्याघ्रजन्मात्तमासाः ध्येयो मुक्तापरागामृतरसकलिता त्रिप्रभः पञ्चवक्त्रः त्र्यक्षः
लं पृथिव्यात्मनेर्मः गन्धं समर्पयामि आकाशात्मनेर्मः पुष्पं समर्पयामि वायुवात्मनेर्मः धूपं समर्पयामि क्षममृतात्मनेर्मः नैवेद्यं समर्पयामि संसोमात्मनेर्मः ताम्बूलं समर्पयामि गन्धारि पञ्चोपचारि सम्पूज्य सकलाराधनैस्वर्चितमस्तु द्वादशनापूजां करिष्ये। ॐ महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासदे नमः कामाङ्गनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः द्वादशनामपूजां समर्पयामि। महागणाधीश्वराय नमः साम्बसदाशिवमूर्तये नमः धूपमाघ्रापयामि वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आघ्रेयसर्वदेवानां धूपोऽयं प्रतिगृह्यताम् धूपमाघ्रापयामि साज्यं त्रिवत्संयुक्तं गन्धेनायोजितं मया दीपं ग्रहाण देवेशा त्रैलोक्यमितापः दीपं दर्शयामि। नैवेद्यार्थे ओं विश्वामित्र ऋषिः गायत्री छन्दस्विता देवता तत्सवितुर्वरेण्यं भर्गो देवस्नेमिः धियो यो नः प्रचोदयात् तिष्ठम् अमृती भव। सत्यं त्वर्थेन रतन्त्वास्तेर्वर्षिञ्चामि साम्प्रदाचुमूर्तनेर्मः महागणाधीश्वरान् महानैवेद्यार्थे इदं नाളിकेरखण्डं च कदलीफलं च महानैवेद्यं निवेदयामि तत्सदमृतमस्तु अमृतो वस्त्रमृती स्वाहा। ॐ प्राणाय स्वाहा अपानाय स्वाहा ॐ यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा। कृपया परिरक्ष्यतां बुद्धे अमृतमान् इयं समर्पयामि। साम्ब सदाशिवरुद्राय नमः महागणाधीश्वराय नमः समर्पिता नाളിकेरखण्डं च कदलीफलं च महानैवेद्यं विसर्जयामि तृप्तिरस्तु। अधिकपुण्यफलप्राप्त्यर्थे वेदोक्तकर्पूरमङ्गलनीराजने विनियोगः। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्वभां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः प्रवीरणाय नमो बलवीरणाय नमो बलाय नमो बलप्रवचनाय नमः सर्वभूतगणाय नमो नमः घोरे अभ्यो घोरे अभ्यो घोरे घोरेभ्यः सर्वेभ्यो मुक्ते अस्त्रिरूपेभ्यः पुरुषायुद्धे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात्। ईशानसर्वविद्यानामीश्वरसर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा यो मे शिवाशिवो सम्प्रदायवरुद्राय नमः। ॐ पूर्णं मधव्यो सारीति एकथा ब्रह्म उपहरति एकथैव विद्यमान आदित्येतो दधाति। ॐ विश्वतश्चक्षुरुपविश्वतोमुख विश्वतोमुखस्वात् जनयन् देव एकः द्वादशावते द्वादशमासा अस्मत्रः संवत्सरमेवावृन्धे औन्दे भवते ऊर्ध्ववृन्धे चित्रानक्षत्रं भवति चित्रं वा एतत्वं वा एतस्वमेतस्वृद्धै एव बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम्। वेदोक्तकर्पूरमङ्गलनीराजनदीपं दर्शयामि रक्षां धारयामि। ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः श्रीरसादरं श्रीविघ्नेश्वराय नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः। यो वेदादो स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रगतिलेनस्य यः परः स महेश्वरः। वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि। यानि कानि च पापानि धर्मान्तर्गतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापात्मा पापसम्भवः त्राहि मां कृपया देव शरणागतवत्सला। प्रदक्षिणनमस्कारादि सर्वोपचारपूजा समर्पयामि पश्चात् प्रसन्नपूजां करिष्ये। ॐ महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासदे नमः कामाङ्गनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः प्रसन्नपूजां समर्पयामि। प्रसन्नार्घ्यं समर्पयामि। सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय बालचन्द्राय गजाननाय नमः
महागणपतिर्मा प्रसन्नभूतप्रसन्नार्घ्यं समर्पयामि। यस्य स्मृत्यादनामोक्त्या पूजाक्रियादिषु न्यूनं सम्पूर्णतां यासद्यो वन्दे तमच्युतम्। इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारतः जाग्रत्स्वप्नसुषुप्त्यवस्थासु मनसा वाचाकर्मणास्ताभ्यां पद्भ्यामुदरेण शिष्टा यत्स्मृतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै सदाशिवाय समर्पयामि। अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरः प्रीयताम्। तत्सद्ब्रह्मार्पणमस्तु। स्वस्ति श्रद्धां वेदां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं देरमारोग्यं देहि मे परमेश्वर। ॐ इडा देवहोर्मनुर्यज्जनेर्बृहस्पतिरुक्थावतारिषगं सिषद्विश्वे देवासो उक्तवाचः पृथिवीमातर्मामाहिकं सेर्मधुवनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं वा देवा अवन्तु शोभायै पितरोऽनुवदन्तु। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।